श्रीश्यामस्तोत्रम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिं चक्रपाणिमुत्तमं गुणाकरं कृपानिधिं श्यामदेवमीश्वरं नमामि पापनाशनम्। वेणुगानतत्परं स्वगोप्यगोपमण्डलम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम्। चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम्। अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिं चक्रपाणिमुत्तमं गुणाकरं कृपानिधिं श्यामदेवमीश्वरं नमामि पापनाशनम्। वेणुगानतत्परं स्वगोप्यगोपमण्डलम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम्। चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम्। अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिं चक्रपाणिमुत्तमं गुणाकरं कृपानिधिं श्यामदेवमीश्वरं नमामि पापनाशनम्। वेणुगानतत्परं स्वगोप्यगोपमण्डलम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम्। चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम्। अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिं चक्रपाणिमुत्तमं गुणाकरं कृपानिधिं श्यामदेवमीश्वरं नमामि पापनाशनम्। वेणुगानतत्परं स्वगोप्यगोपमण्डलम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम्। चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम्। अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिं चक्रपाणिमुत्तमं गुणाकरं कृपानिधिं श्यामदेवमीश्वरं नमामि पापनाशनम्।
वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम्
कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम्
चक्रपाणिमुत्तमं गुणाकरं कृपानिधिं श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिं श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिं श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिं श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिं श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम्
श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम्
अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिं चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिं चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिं चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिं चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिं चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम्
कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् अब्जयोनिशूलपाणिपाकशासनादिकैर्देवसिद्धकिन्नरस्य वन्दितं रमापतिम् चक्रपाणिमुत्तमं गुणाकरं कृपानिधिम् श्यामदेवमीश्वरं नमामि पापनाशनम् वेणुगानतत्परं स्वगोप्यगोपमण्डनम् कालचैद्यदन्तवक्त्रमागधादिखण्डनम् पूतनाबकासुरादिकेशिकंसनाशनम् श्यामदेवमीश्वरं नमामि शत्रुनाशनम् चन्द्रहासशोभितं सुपिच्छगुच्छमस्तकम् कुङ्कुमादिचर्चितं विलोभिलोललोचनम् हारकुण्डलद्विषासुशोभिनीलकुन्तलम् श्यामदेवमीश्वरं नमामि विश्वमोहनम् श्रीश्यामस्तोत्रम् श्रीकृष्णार्पणमस्तु। ॐ श्रीकृष्णाय नमः।